अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्रिणः नरेन्द्र मोदी इत्येतस्य उपस्थितौ भारत जॉर्डन प्रतिनिधिमण्डलस्तरस्य वार्ता। द्विपक्षीय सहयोग संवर्धनम् उद्दिश्य प्रदत्तं गतं बलम्। प्रधानमन्त्री मोदी आतङ्कवादं विरुध्य जॉर्डन देशस्य किङ्ग इत्येतस्य प्रतिबद्धतां प्रशंसितवान्। अद्य तावत् जॉर्डन भारत व्यापार मञ्चे सहभागितां समाचरेत् प्रधानमन्त्री मोदी। लोकसभायामद्य शिक्षा जीविका निगमित क्षेत्रेण सम्बद्धं विधेयकत्रयम् उपस्थापयितुं सन्नद्धं प्रशासनम्। राज्यसभायां तावत् समाचर्येत निर्वाचन परिष्कार विषये चर्चा। पश्चिम बंगाल, राजस्थान, गोवा, पुडुचेरी, लक्षद्वीप इत्येतेषु स्थलेषु अद्य प्रकाशितं स्यात् ड्राफ्ट वोटर लिस्ट इत्याख्या सूची। राजनीतिकदलेभ्यः प्रदास्यते हार्ड कॉपी ते पत्रपरा सूची। निर्धारित समये तावत् कर्तुं प्रभविष्यन्ति आपत्तिं दलानि। कोच्चि स्थले अद्य भारतीय नौसेना प्राप्नुयात् स्वदेशी डाइविंग सपोर्ट क्राफ्ट A20 इत्याख्यं पोतम्। जलाभ्यन्तरे अभियानाचरणाय सज्जितः सपोर्ट क्राफ्ट इत्याख्यः पोतः। गतशताब्दस्य एकसप्ततितमे वर्षे पाकिस्तानमालक्ष्य भारतेन प्राप्तस्य जयस्य परिपालनदिनम् अद्य। विजय दिवसावसरे देशः नमति वीरान्। क्रीडावार्तायाम् अद्य अबुधाबी इत्यत्र क्रीडा तत्र समाचरिता स्यात् आगामी IPL इति क्रिकेट क्रीडा प्रतियोगितायै क्रीडकानां चयन प्रक्रिया। 49,300 क्रीडकानां भविष्यति भाग्यनिर्णयः। 77 स्थानानि प्रपूरितानि भवेयुः इत्येतदर्थं प्रयत्नं कुर्युः 10 दलानि। साम्प्रतं वार्ताः विस्तरेण। जॉर्डन देशं गतः प्रधानमन्त्री नरेन्द्र मोदी अद्य जॉर्डन भारत व्यापारिक मञ्चे सहभागितां समाचरेत्। इतः पूर्वं गतदिने प्रधानमन्त्री नरेन्द्र मोदिनं जॉर्डन देशस्य किङ्ग अब्दुल्लाह इत्येतं च अन्तरा अम्मान् इत्यत्र प्रतिनिधिमण्डलस्तरीया वार्ता अभवत्। उभाभ्यां पक्षाभ्यां द्विपक्षीय सहयोगं सुदृढीकरणाय प्रतिबद्धता पुनरुक्ता। प्रधानमन्त्रिणा विश्वासः प्रदर्शितः यत् उभौ अपि देशौ विभिन्नेषु क्षेत्रेषु सहयोगाय विस्तारः स्यात्। प्रधानमन्त्री उक्तवान् यत् उभौ देशौ पारस्परिक सहयोगस्य समस्तान् अतोपि सशक्तान् कुर्यातामिति। प्रधानमन्त्री नरेन्द्र मोदी आतङ्कवादम् उग्रवादं च विरुध्य जॉर्डन देशस्य किङ्ग इत्येतस्य प्रतिबद्धतां प्रशंसितवान्। तत्रैव प्रधानमन्त्री वैश्विक मञ्चे अपि भारत जॉर्डन इत्येते एकेन सहैव स्तः इति उक्तवान्। इस वर्ष हम अपने राजनयिक संबंधों की 75वीं एनिवर्सरी मना रहे हैं। यह मील का पत्थर हमें आने वाले कई वर्षों तक नई ऊर्जा के साथ आगे बढ़ने के लिए प्रेरित करता रहेगा। मुझे पूरा विश्वास है कि आज की बैठक से हमारे संबंधों में गति और गहराई एक नया रूप धारण करेगी। हम ट्रेड, फर्टिलाइजर्स, डिजिटल टेक्नोलॉजी, इंफ्रा और पीपल टू पीपल टाइज जैसे क्षेत्रों में सहयोग आगे बढ़ाएंगे। तत्रैव जॉर्डन इत्येतस्य किङ्ग इत्यसौ प्रधानमन्त्रिणः अभिनन्दनं कुर्वन् भारतेन सह सुदृढां मैत्रीं महत्वाधायिनीं प्राह। This visit reflects decades of friendship, mutual respect and productive cooperation between our two nations. Our nations enjoy a strong partnership and a shared desire to advance prosperity for our peoples. And over the years, our collaboration has expanded across multiple sectors. Your visit today provides an important opportunity to chart new paths of economic cooperation across industry, ICT, pharmaceuticals, agriculture, energy, and many more promising fields of mutual benefits for our people.
प्रधानमंत्री नरेंद्र मोदी जॉर्डन देशं प्राप्तः तत्र द्विदिवसीययात्रायै तदीयां राजधानीम् अम्मान् इत्यत्र गतः। प्रधानमन्त्रिणः अभिनन्दनान्य जॉर्डन देशस्य प्रधानमन्त्री जाफर हसन इत्यसौ विमानपत्तने उपस्थितः आसीत्। एतस्मिन् अवसरे तत्रत्य प्रधानमन्त्रिणं समेत्य औद्योगिकप्रकरणमन्त्री इत्यादयः अनेके मन्त्रिणः प्रधानमन्त्रिणः भव्यं सोत्साहं स्वागतम् अकुर्वन्। अथापि प्रधानमन्त्री मोदी तत्रत्येन गार्ड ऑफ ऑनर इत्येतेन पुरस्कारेण सम्मानितः जातः। अवधेयमस्ति यत् विगतेषु 37 वर्षेषु कस्यापि भारतीय प्रधानमन्त्रिणः जॉर्डन देशस्य इयं प्रथमा पूर्ण द्विपक्षस्तरीया यात्रा अस्ति। अथापि उभयदेशयोः कूटनीतिकसम्बन्धानां स्थापनायाः 75 वर्षाणि पूर्यन्ते। तत्रैव यदा प्रधानमन्त्री नरेंद्र मोदी जॉर्डन इत्येतस्य राजधानीम् अम्मान् इत्यत्र विश्रान्तिगृहं प्राप्तवान् तत्र हस्तेषु त्रिवर्णध्वजम् उत्तोलयन्तः जनाः भारत माता विजयतां मोदी मोदी इत्युद्घोषान् अब्रुवन्। प्रधानमन्त्री हस्तौ सम्पुटीकृत्य तेषाम् अभिवादनं कृतवान्। तत्रैव अम्मान् स्थले प्रधानमन्त्रिणः अभिनन्दनाय भारतीय समुदायः परम्परागतविधिना स्वागतं कृतवान्। एतस्मिन् अवसरे कलाकाराः गणेशवन्दनां, शिवस्तुतिं च आश्रित्य कथकं, भारतनाट्यं च प्रस्तुतवन्तः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य प्रभृति डिसेम्बर मासस्य 22 दिनाङ्कं यावत् कर्णाटक, तमिलनाडु, तेलंगाना राज्यानां यात्रां करोति। एतस्मिन् क्रमे प्रथमं तावत् राष्ट्रपतिवर्या अद्य कर्णाटक राज्यस्य माण्ड्या जनपदे स्थिते मालवल्लीस्थले आदिजगद्गुरोः शिवरात्रीश्वर शिवयोगी महास्वामिवर्यस्य 660-तमस्य जयन्ती समारोहस्य उद्घाटनं कुर्यात्। तत्रैव 17 दिनाङ्के राष्ट्रपतिः तमिलनाडुराज्यस्य वेल्लोर स्थिते स्वर्णमन्दिरे दर्शनं पूजनं च समाचरेत्। ततः परम् असौ शीतकालीनप्रवासार्थं सिकन्दराबाद स्थलस्य बेलार्मे स्थिते राष्ट्रपतिनिलयम् इत्यत्र प्राप्स्यति। डिसेम्बर मासस्य 19 दिनाङ्के राष्ट्रपतिवर्या हैदराबादे तेलंगाना लोकसेवायोगद्वारा आयोजिते लोकसेवायोगानाम् अध्यक्षाणां राष्ट्रियसम्मेलनस्य उद्घाटनं कुर्यात्। तत्रैव डिसेम्बर मासस्य 20 दिनाङ्के राष्ट्रपतिवर्या हैदराबादे एव भारत का शाश्वत ज्ञान, शांति और प्रगति के मार्ग इति विषयम् अभिलक्ष्य आयोजयिष्यमाणं सम्मेलनं सम्बोधयेत्। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य इस्राएल देशं गच्छेत्। तत्र असौ स्वीयम् इस्राएल देशस्य समकक्षं गिडियन सार इत्येतं सम्मिल्य द्विपक्षीयां वार्तां कुर्यात्। एतासु वार्तासु भारत इस्राएल सम्बन्धानां विभिन्नेषु उपक्रमेषु, पारस्परिकहितानां विषयेषु अथ क्षेत्रीयेषु स्थितिप्रकरणेषु अपि चर्चा भवेत् इति सम्भाव्यते। तत्रैव विदेशमन्त्री डॉक्टर एस जयशंकरः गतदिने संयुक्तारबामीरातस्य उपराष्ट्रपतिं मिलितवान्। मेलनस्य छायाचित्राणि सामाजिके सञ्जालपटले एक्स इत्यत्र संविभाजयन् विदेशमन्त्री लिखितवान् यत् अबुधाबीत्यत्र संयुक्तारबामीरातस्य उपराष्ट्रपतिना महामहिम शेख मंसूर बिन जायद बिन सुल्तान अल नाह्यान इत्येतेन समं मेलनस्य सौभाग्यं प्राप्तवान्। आर्थिकरक्षासहयोगम् इतः अपि सुदृढं कर्तुं सार्थकचर्चा जाता। संसदः शीतकालिके सत्रे अद्य लोकसभायां राज्यसभायां च महत्वाधायि विधायिकार्यं प्रस्तावितमस्ति। लोकसभायां प्रश्नकालात् पश्चात् त्रिषु प्रमुखेषु विधेयकेषु चर्चा स्यात्।
केन्द्रीय शिक्षा मंत्री धर्मेन्द्र प्रधानः लोकसभायाम् अद्य ऐषमः विकसित भारत शिक्षाधिष्ठान विधेयकं संयुक्त संसदीय समित्यै प्रेषणाय प्रस्तावं स्थापयेत्। तत्रैव ग्रामीण विकास मंत्री शिवराज सिंह चौहानः सदनस्य पटले विकसित भारत आजीविका मिशन इत्येतेन सम्बद्धं ग्रामीण विधेयकम् उपस्थापयेत्। अतः अतिरिच्य वित्तमंत्री पदासीना निर्मला सीतारमण वर्या लोकसभायां बीमा कानून अर्थात निगमित विधि संबद्ध संशोधन विधेयकम् उपस्थापयेत्। तत्रैव राज्यसभायां तावत् समाचर्येत निर्वाचन परिष्कार विषये चर्चा इत्यवधेयम्। पश्चिम बंगाल, राजस्थान, गोवा, पुदुचेरी, लक्षद्वीप इत्येतेषु स्थलेषु अद्य ड्राफ्ट वोटर लिस्ट इत्याख्या सूची प्रकाशितं स्यात्। राजनीतिकदलेभ्यः हार्ड कॉपी इति पत्रपरा सूची प्रदास्यते। निर्धारित समये तावत् आपत्तिं दलानि कर्तुं प्रभविष्यन्ति इति अस्ति सूचना। कोच्चि स्थले अद्य भारतीय नौसेना स्वदेशी डाइविंग सपोर्ट क्राफ्ट A20 इत्याख्यं पोतं प्राप्नुयात्। जलाभ्यन्तरे अभियानाचरणाय सपोर्ट क्राफ्ट इत्याख्यः पोतः सज्जितः अस्ति। राष्ट्रीय स्वयंसेवक संघ प्रमुखः डॉक्टर मोहन भागवतः अंडमान निकोबार इत्येतस्य त्रिदिवसीय यात्राकाले एकतायाः सांस्कृतिक गौरवस्य च कृते आह्वानं कृतवान्। श्री विजयपुरे विराट हिंदू सम्मेलन समित्या आयोजितं कार्यक्रमं सम्बोधयन् असौ उक्तवान् यत् सांस्कृतिकात्मबोधस्य प्रारम्भः गृहादेव स्यात्। देशस्य संवर्धनाय हिन्दुभिः एकत्रीभूय दायित्ववशः कार्यं कर्तव्यम्। विश्वं प्रायः एकतां समानताया सम्बद्धं कृत्वा पश्यति, किन्तु हिंदू समाजः सदा विविधतायाम् एकतया सह पुष्पितः फलितश्च भवति। भारतीय जनता पार्टी इत्येतस्य दलस्य नवनियुक्तः राष्ट्रीयः कार्यकारी अध्यक्षः नितिन नबीनः भाजपा इति दलस्य मुख्यालयं प्राप्य कार्यभारं गृहीतवान्। एतस्मिन् अवसरे दलस्य वरिष्ठनेतृभिः तस्य स्वागतं विहितम्। भारतीय जनता पार्टी इत्येतेन दलेन संजय सरावगी इत्यसौ बिहारप्रदेशस्य अध्यक्षः चितः अस्ति। संजय सरावगी दरभंगा सादर आसन्दिकातः विधायकः अस्ति। अवधेयमस्ति यत् असौ नीतीशकुमारस्य विगत परिषदि राजस्व भूमि परिष्कार मन्त्री आसीत्। अद्य विजय दिवसः अस्ति। पाकिस्तानमालक्ष्य गतशताब्दस्य 71तमे वर्षे सञ्जाते युद्धे भारतेन प्राप्तस्य ऐतिहासिक विजयस्य स्मृतौ दिनमिदमाचर्यते। अत्रावसरे रक्षामन्त्री राजनाथ सिंहः अथ सकलसेना प्रमुखः जनरल अनिल चौहानः राष्ट्रीय युद्धस्मारके पुष्पाञ्जलिम् अर्पयेताम्। क्रीडावार्तायाम् अद्य आबुधाबी इत्यत्र क्रीडाङ्गणे आगामि IPL इति क्रिकेट क्रीडा प्रतियोगितायै क्रीडकानां चयनप्रक्रिया समाचरिता स्यात्। 49,अधिक-300 क्रीडकानां भाग्यनिर्णयः अत्रान्तरे भविष्यति। तत्रैव 77 स्थानानि प्रपूरितानि भवेयुः इत्येतदर्थं प्रयत्नं कुर्युः 10 दलानि। एतेन सहैव वार्ता संस्करणमेतत् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।